कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयीभव वेङ्कटशैलपते स चतुन्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमने शरणगतवत्सलसारनिधे परिपालय मां दृशशैलपते अतिवेन तया तव दुर्विषयैरनुवेन कृतैरपरा दशतैः भरितं परितं वृषशैलपते परया कृपया परिपाहि हरे अदिवेङ्कटशैलमुदारमते जनताभिमतादिकदा न परदेवतया गदिया परं कलये कलवेणुरवावसगोपवधू शतकोटिवृतात् स्मरकोटिसमात् प्रतिवल्लविकाभिमतात् सुखदात् वसुधेवसुतान्न परं कलये अभिराम गुणकारधासरथे जगदीकदनुद्धर धीरमते रघुनायक राम धी रमेश विभो वरदो भव देव दया जलधे अपनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघसरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे विना वेङ्कटेशं न नाथो सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेशं प्रसीद प्रसीद प्रियं वेङ्कटेशं प्रयच्छ प्रयच्छ अहं दूरतस्ति पदाम्बुजयुग्म गत्य सेवां करोमि सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश अज्ञानिनामया दोष अशेषान् विहितान् हरे क्षमस्वत्वं क्षमस्वत्वं क्षमस्व